अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। बिहार विधानसभा निर्वाचनस्य प्रथमचरणगता अधिसूचना प्रकाशिता स्यात् अद्य। नवंबर मासस्य 6 दिनाङ्के 1,विंशत्यधिकैकशतसंख्याकेषु आसनेषु जायेत मतदानम्। एनडीए इण्डी इत्येतयोः महासंयुत्योः आसनावण्टनमालक्ष्य जायमानः संघर्षः। जनसुराजदलेन तावत् स्वप्रत्याशीनां विहिता घोषणा। गाजा संघर्ष विराम प्रक्रियां निरीक्षेत 200 संख्याकानां संयुक्तराज्यामेरिकीयानां सैनिकानां दलम्। ट्रम्प इत्यसौ उद्घुष्टवान् सोमवासरं मंगलवासरं यावद् वा बन्धकाः भवेयुः मोचिताः। तावत् प्रधानमन्त्री मोदी ट्रम्प नेतन्याहू इत्येताभ्यां सह दूरभाषगतं संवादं संसाध्य सहमतिमेतामालक्ष्य विहितवान् स्वागतम्। नवदिल्ल्याम् अद्य भारत-अफगानिस्तान-देशयोः विदेशमन्त्रिणोः भवेत् मेलनम्। अद्य द्विपक्षस्तरीयान् सम्बन्धान् क्षेत्रीयप्रकरणानि च अवलम्ब्य भवेत् नेतृद्वयमध्ये संवादः। उच्चतमन्यायालये अद्य जायेत अनेक महत्वपूर्णप्रकरणेषु वादश्रवणम्। करूर जनसम्मर्द सम्भ्रम प्रकरणं, जम्मू कश्मीर प्रदेशस्य राज्यरूपेण पुनः प्रवर्तनम्, अथ दिल्ल्यां राष्ट्रिय राजधानी क्षेत्रे च पर्यावरणानुकूलानाम् आग्नेयक्रीडनकानां निर्माणं विक्रयणं च उद्दिश्य जायेत वादश्रवणम्। अथ भारत वेस्ट इंडीज दलयोः मध्ये निकषद्वयस्पर्धान्वितायाः श्रृङ्खलायाः द्वितीया निकषस्पर्धा अद्य प्रभृति नवदिल्ल्याम् आरभते। प्रथमां निकषस्पर्धां विजित्य भारतीयं दलं तावत् श्रृङ्खलायाम् अग्रेसरत्वमस्ति भजमानम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी भारतं ब्रिटेन देशं च सहज सहभागी राष्ट्रद्वयरूपेण निरूपितवान्। प्रधानमन्त्री लोकतन्त्रं स्वतन्त्रतां विधिशासितं राज्यस्वरूपं च द्वयोः राष्ट्रयोः सम्बन्धस्य आधारत्वेन प्रत्यपादयत्। मुम्बईनगरे ब्रिटेन देशस्य प्रधानमन्त्रिणा कीर स्टार्मर इत्येतेन सह संयुक्तं पत्रकारसम्मेलनं सम्बोधयन् प्रधानमन्त्री मोदी एतदपि निरूपितवान् यत् राष्ट्रद्वयं वस्तुतः वैश्विकस्थिरतां तद्गतां च आर्थिकप्रगतिम् उद्दिश्य सर्वतः प्रतिबद्धमस्ति इति। तावदसौ भारत ब्रिटेन देशयोः मध्ये व्यापकार्थिकवाणिज्यिकसहमति विषये ख्यापितवान् यत् एतया सहमत्या भारताय आयातगतव्यये न्यूनीकरणं जायेत, अथ च युवजनेभ्यः नूतनाः वृत्त्यवसराः सृष्टाः स्युः इति। इतः पूर्वं प्रधानमन्त्री नरेन्द्र मोदी मुम्बईनगरे आयोजिते ऐषमः ग्लोबल फिनटेक फेस्ट इत्याख्ये कार्यक्रमे भागं गृहीतवान्। तत्र प्रधानमन्त्रिणा समं ब्रिटेनदेशीयः तस्य समकक्षः कीर स्टार्मर इत्यसौ अपि सम्मिलितः अभवत्। जियो वर्ल्ड सेण्टर इत्याख्ये सम्मेलनकेन्द्रे 75 देशानां प्रतिनिधयः समागताः। वित्तीयनीतिसंवादे अथ एतत् सहयोगदिशि ग्लोबल फिनटेक फेस्ट इत्यस्य 6ठमेतत् संस्करणं महत्वपूर्णमस्ति प्रोच्यमानम्। सम्मेलने तावत् प्रधानमन्त्री नरेन्द्र मोदी स्वके सम्बोधने गतवर्षदशके प्रविधिसुशासनयोः समावेशनसहकृतस्य जनकल्याणस्य विषये प्रतिपादितवान्। प्रधानमन्त्री लोकतन्त्रीकरणम् आश्रित्य अर्जितानां भारतीयोपलब्धीनां प्रशंसां ग्लोबल फिनटेक फेस्ट इत्येतस्मिन् कार्यक्रमे विहितवान्। तावत् प्रधानमन्त्री प्रोक्तवान् यत् भारतं मानवतायाः कल्याणाय अथ एतस्याः शक्तीकरणाय स्वानुभवं विश्वसमुदायेन समं संविभाजयन् अस्ति। हम दूसरे देशों को टेक्नोलॉजी शेयर करने के साथ ही टेक्नोलॉजी डेवलप करने में भी मदद दे रहे हैं, और ये डिजिटल एड नहीं है, वरना दुनिया में कई लोगों को शौक है, हम एड दे रहे हैं। समझदार को इशारा काफी है। ये एड नहीं है, बल्कि डिजिटल एम्पावरमेंट है। ब्रिटेनदेशीयः प्रधानमन्त्री कीर स्टार्मर इत्यसौ भारतेन सह सहयोगः अत्यन्तं महत्वपूर्णः इति निरूपितवान्। उभयोः देशयोः मध्ये आर्थिक-वाणिज्यिक-सहयोगविषयाणां माहात्म्यनिरूपणक्रमे असौ भविष्यगतनूतनावसराणां विषये अपि स्वविचारं प्रकटितवान्।
तावदुभयोः देशयोः सहभागितां निध्याय ब्रिटेनदेशस्य प्रधानमन्त्रिणा द्विपक्षस्तरीयसहयोगमालक्ष्य तत्र नवीनतां शीर्षतां प्रति च स्वप्रतिबद्धताम् आम्रेटितवान्। ब्रिटेनदेशीयः प्रधानमन्त्री स्वसम्बोधनस्य समारम्भं हिन्दीभाषाम् अनुसृत्य विहितवान् इति विशेषतः अवधातव्यतथ्यम्। मुझे यहाँ आकर बहुत खुशी हुई। I hope that was roughly right. But look, it's fantastic to be here with all of you and with Prime Minister Modi, and just to see the room as vibrant and energetic as this is fantastic. In India's financial and economic capital, Namaskar. Mumbai. बिहार राज्ये विधानसभा निर्वाचनात् पूर्वं प्रथमचरणगता अधिसूचना अद्य प्रकाशिता स्यात्। ध्यातव्यमस्ति यत् बिहार राज्ये 43,200 संख्याकेभ्यः विधानसभासनेभ्यः मतदानं चरणद्वये भविष्यति। प्रथमचरणगतं मतदानं नवम्बर मासस्य 6 दिनाङ्के 21,100 संख्याकेषु आसनेषु भविष्यति। तावत् एनडीए इंडी इत्येतयोः महासंयुत्योः आसनाबण्टनमालक्ष्य संघर्षः प्रवर्तमानः अस्ति। एतन्मध्ये जनसुराज दलेन परं स्वप्रत्याशीनां घोषणा विहिता अस्ति। बिहार विधानसभा निर्वाचनस्य अन्तर्गतं मतदातॄणां विशेषगहन पुनरीक्षण प्रकरणमाश्रित्य उच्चतमन्यायालये वादश्रवणं जातम्। तावद् वादश्रवणावधौ न्यायाधीशः बागची इत्यसौ निरूपितवान् यत् न्यायालयस्य पार्श्वे समागतं किमपि प्रतिवेदनं तथ्यानां निरीक्षणप्रक्रियायाः अन्तर्गतं भवेत् इति। एतादृशाः जनाः येषां जनसम्पर्कः समुचितः अस्ति ते विधिगतसेवाधिकारान् प्रति किमर्थं न प्रयासं कुर्वन्ति, तेभ्यः च निःशुल्करूपेण विधिसुविधा अपि उपलब्धा अस्ति इति सूच्यते। एतन्मध्ये सम्बद्धप्रकरणस्य आगामि वादश्रवणम् अक्टोबर मासस्य 16 दिनाङ्के निर्धारितमस्ति। निर्वाचनायोगस्य अधिवक्ता राकेश द्विवेदी संसूचितवान् यत् मतदातृसूचीतः सहस्राधिकसंख्याकानां जनानां नामापसारणस्य प्रबलता पूर्णतः निरर्थिका अस्ति इति। नवम्बर मासिकात् विनिर्धारितात् बिहार विधानसभा निर्वाचनात् पूर्वं निर्वाचनायोगेन महीयान् निर्णयः स्वीकृतः। आयोगेन निर्वाचने स्पष्टताम् अथ निष्पक्षतां सुनिश्चेतुं भूयोऽपि 1,50,00,000 अधिकारिणः नियुक्ताः सन्ति। निर्वाचनप्रक्रियायाः निरीक्षणार्थम् 1,70,863,1,00,000 संख्याकेषु मतदातृकेन्द्रेषु वस्तुतः एतत् संख्याकाः अधिकारिणः नियुक्ताः भविष्यन्ति। निर्वाचनायोगः सर्वान् अधिकारिणः आलक्ष्य विनिर्दिष्टवान् यत् तैः आचारसंहितायाः पालनम् अथ मतदातॄणां परिदेवनानां ससमयं समाधानमपि विधेयम्। अवधातव्यमस्ति यत् बिहारराज्ये चरणद्वये नाम नवम्बर मासस्य 6, 11 च दिनाङ्के मतदानम् अथ नवम्बर मासस्य एव 14 दिनाङ्के च मतगणना भविष्यति। उच्चतमन्यायालये अद्य अनेक महत्वपूर्णप्रकरणेषु वादश्रवणं जायेत। करूर जनसम्मर्द सम्भ्रम प्रकरणं, जम्मू कश्मीर प्रदेशस्य राज्यरूपेण पुनः प्रवर्तनम् अथ दिल्ल्यां राष्ट्रिय राजधानी क्षेत्रे च पर्यावरणानुकूलानाम् आग्नेयक्रीडनकानां निर्माणं विक्रयणं च उद्दिश्य अद्य उच्चतमन्यायालये विशेषतः वादश्रवणं जायेत। अफगानिस्तान देशस्य विदेशमन्त्री आमिर खान मुत्ताकी इत्यसौ भारतयात्रायामस्ति। तावत् 21,200 ऑगस्ट मासे तालिबान देशस्य अफगानिस्तानदेशे नियन्त्रणात् परम् अफगानिस्तानदेशपक्षतः एषा हि प्रथमा मन्त्रिस्तरीया यात्रा अस्ति। अद्य विदेशमन्त्री डॉ एस जयशंकरः तेन सह द्विपक्षस्तरीयसम्बन्धेषु अथ क्षेत्रीयप्रसङ्गेषु अपि चर्चां कुर्यात्। केन्द्रीयः गृहमन्त्री अमित शाहः ह्यः जम्मूकश्मीरोपराज्यपालं मनोज सिन्हा इत्येतम् अथ अन्यान् अधिकारिणः च सम्मिल्य जम्मूकश्मीरप्रदेशगतं सुरक्षापरिदृश्यमाश्रित्य समीक्षात्मकम् उपवेशनम् अनुष्ठितवान्। छत्तीसगढ़ राज्यस्य मुख्यमंत्री विष्णुदेव साय इत्यसौ नक्सलवादस्य विषये पुनरपि मोदी प्रशासन प्रतिबद्धतां प्रकाशितवान्। तेन उक्तं यत् अग्रिमवर्षस्य मार्च मासस्य अन्तं यावत् नक्सलवादस्य समूलम् उन्मूलनं स्यात् इत्येवं माननीययोः प्रधानमन्त्री गृहमन्त्रिणोः सत्सङ्कल्पः निश्चयेन परिपूर्णः भूयात् इति। भाजपा इत्येतस्य दलस्य नेता तरुण चुघ इत्यसौ उक्तवान् यत् भाजपा इत्येतत् दलम् एतस्मिन् क्रमे अपि निर्वाचनेषु उपनिर्वाचनेषु च उत्तमं प्रदर्शनं कुर्यात्। तावदसौ जम्मूकश्मीरप्रदेशस्य मुख्यमन्त्रिणं
उमर अब्दुल्ला इत्येतमालक्ष्य आक्षिप्तवान् यत् तस्य कार्यकालः एकवर्षावधिकः जातः, परन्तु तेन न एका अपि प्रतिज्ञा स्वीया इदानीं यावत् पूरिता अस्ति इति धिक्। अयोध्यानगर्यां श्रीराममन्दिरस्य अवशिष्टं निर्माणकार्यं शीघ्रमेव सम्पत्स्यते। एतस्य वर्षस्य नवम्बर् मासस्य 25 दिनाङ्के श्रीराममन्दिरे ध्वजारोहणकार्यक्रमस्य आयोजनं भविष्यति, यत्र प्रधानमन्त्री नरेन्द्रमोदी सम्मिलितः भविष्यति। शुभावसरमिदमालक्ष्य तत्र अयोध्यानगर्यां श्रीरामजन्मभूमितीर्थक्षेत्रन्यासेन सर्वाः सज्जाः विधीयमानाः सन्ति। एतं कार्यक्रमं निध्याय मन्दिरनिर्माणसमितिः उपवेशनमपि विहितवती, यत्र ध्वजारोहणकार्यक्रमम् अवलम्ब्य विस्तृतचर्चानुषङ्गेण कल्पितस्य ध्वजस्य स्वरूपवर्णप्रतीकचिह्नादिविषयान् समाश्रित्य विमर्शः जातः। मन्दिरसमितेः अध्यक्षः नृपेन्द्रमिश्रः तावत् संसूचितवान् यत् नवम्बर् मासस्य 25 दिनाङ्कात् परं श्रद्धालुभ्यः समस्ते मन्दिरप्राङ्गणे प्रवेशार्थम् अनुमतिः प्रदास्यते इति। आदरणीय प्रधानमंत्री जी 25 नवंबर को आएंगे। वह एक प्रकार से मंदिर की पूर्णता की घोषणा भी मानी जाएगी। प्रायः यह प्रश्न पूछा है कि ये सब निर्माण तो पूर्ण हो रहा है, लेकिन श्रद्धालु वहां पर जाकर कब देख सकेंगे? 25 नवंबर के बाद उन्हें पूरे परिसर में जाने की अनुमति होगी। संयुक्तराज्यामेरिकीयानां सैनिकानां 200 संख्याकानां दलं गाजा संघर्षविरामप्रक्रियां निरीक्षेत। ट्रम्प इत्यसौ तावत् उद्घुष्टवान् यत् सोमवासरं मङ्गलवासरं यावद् वा बन्धकाः नाम पक्षद्वयाश्रिताः एव मोचिताः भवेयुः। तावत् प्रधानमन्त्री नरेन्द्रमोदी ट्रम्प नेतन्याहू इत्येताभ्यां सह दूरभाषगतं संवादं संसाध्य सहमतिमेतामालक्ष्य तयोः स्वागतं विहितवान्। भारत वेस्टइण्डीज़ दलयोः मध्ये निकषद्वयस्पर्धान्वितायाः शृङ्खलायाः द्वितीया निकषस्पर्धा अद्य प्रभृति नवदिल्ल्याम् आरभते। प्रथमां हि निकषस्पर्धां विजित्य भारतीयं दलं तावत् निकषशृङ्खलायाम् अग्रेसरत्वमस्ति भजमानम् इति क्रीडाप्रेमिभ्यः अवज्ञातमेव तथ्यम्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।